Radhe Krishna, Om Shri Gurubhyo Namaha. Sriman Narayaneeyam, Dashakam number 65. Rasakridai 1, Gopinam Bhagavat Sameepa Gamanam. Tune Moksha. गोपीजनाय कथितं नियमावसाने मारोत्सवं त्वमत साधयितुं प्रवृत्तः। सान्द्रेण चान्द्रमहसा शिशिरीकृताशे प्रापूरयो मुरलिकां यमुना वनान्ते। सम्मूर्छनाभिरुदितस्वरमण्डलाभिः सम्मूर्छयन्तमखिलं भुवनान्तरालं त्वद्वेणुनादमुपकर्ण्य विभोतरुण्यः तत्तादृशं कमपि चित्तविमोहमापुः। तागेहकृत्य निरतास्तनयप्रसक्ताः कान्तोपसेवनपराश्च सरोरुहाक्ष्यः। सर्वं विसृज्य मुरलीरवमोहितास्ते कान्तारदेशमयि कान्ततनो समेताः। काश्चित् निजाङ्गपरिभूषणमातदानाः वेणुप्रणादमुपकर्ण्य कृतार्थभूषाः। त्वामागताननु तदैव विभूषिताभ्यः ता एव संरुरुचिरे तव लोचनाय। हारं निदम्बभुवि काचन धारयन्ती काञ्चीं च कण्डभुवि देव समागता त्वां। हारित्वमात्मजगणस्य मुकुन्ददुप्यं व्यक्तं बभाष इव मुक्तमुखी विशेषात्। काचित् कुचे पुनरसज्जितकञ्जुलीकां व्यामोहतः परवधूभिरलक्ष्यमाणां त्वामाययौ निरुपमप्रणयादिभार राज्याभिषेकविदये कलशीतरेव। काश्चिद् गृहात् किल निरेतुमपारयन्त्यः त्वामेव देवहृदये सुदृढं विभाव्य। देहं विधूय परचित् सुखरूपमेकं द्वामाविशन् परमिमाननुधन्यधन्याः। जारात्मना न परमात्मतया स्मरन्त्यः नार्यो गताः परमहंसगतिं क्षणेन। तं त्वां प्रकाश परमात्मतनुं कदञ्चित् चित्ते वहन्नमृतमश्रममश्नुवीय। अभ्यागताभिरभितो व्रजसुन्दरीभिः मुक्तस्मिदार्द्रवदनः करुणावलोकी। निस्सीमकान्तिजलदस्त्वमवेक्ष्यमाणः विश्वैकहृद्यहर मे पवनेशरोगान्। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द। राधेकृष्ण।